अभिवादे अहमस्मि नारायण दत्तमिश्रः अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे आदौ प्रमुखाः वार्ताः। प्रधानमन्त्रिणः नरेन्द्रमोदिनः इथियोपिया देशस्य यात्रायाः क्रमे देशद्वयगतसहभागिता स्पृशति नवीनशिखरम्। प्रधानमन्त्री इथियोपिया देशस्य सर्वोच्चसम्मानेन द ग्रेट ऑनर निशान ऑफ इथियोपिया इत्येतेन सम्मानितः सन् स्वकृतज्ञताम् अभिव्यक्तवान्। अद्य प्रधानमन्त्री तावत् इथियोपिया देशस्य संसदं सम्बोधयितुं सिद्धः। अद्य लोकसभायां विकसित भारत जी रामजी इत्याख्य विधेयकस्य अभ्युपगमनाय प्रयासं कुर्यात् प्रशासनम्। मनरेगा इत्येतस्य स्थाने प्रस्तुतायाः नूतनयोजनायाः विरोधं कुर्वाणः अस्ति विपक्षः। गोवा गताग्निकाण्ड प्रकरणे आरोपितयोः लुथरा भ्रात्रोः अद्य दिल्लीतः गोवा राज्यं प्रति नयनं कुर्यात् आरक्षिबलम्। 25 जनानां मृत्योः अभियोगिनौ तौ न्यायालये तत्र उपस्थितौ स्याताम्। भारतीय नौसेना अद्य अवाप्नुयात् स्वकीयं द्वितीयं MH604 इत्यभिधेयम् उदग्र विमानदलम्। गोवा राज्ये INS हंसा इत्यत्र INS 335 ऑस्प्रे इत्याख्यम् उदग्रयानमपि अद्य सेवायां स्यात् प्रवृत्तम्। अथ कैमरन ग्रीन इत्यसौ IPL इत्यस्य क्रीडा समायोजन विशेषस्य इतिहासे सर्वतः अधिकधनराशिना क्रीतः महत्तमः वैदेशिकः क्रीडकः संवृत्तः। ह्यः अभवत् IPL इत्येतस्मै ऐषमः समायोजनाय क्रीडकान् आलक्ष्य सघोष क्रयण विक्रयण क्रमः। साम्प्रतं वार्ताः विस्तृतीकृताः। प्रधानमन्त्री नरेन्द्र मोदी इथियोपिया देशस्य सर्वोच्च नागरिक सम्मानेन अलङ्कृतः जातः। प्रधानमन्त्रिणे मोदिने सर्वोच्च नागरिक सम्मान प्रदातृषु देशेषु 28तमः इथियोपिया देशः अस्ति। सम्मानम् एतं स्वीकुर्वन् प्रधानमन्त्री मोदी उक्तवान् यत् सम्माननम् एतत् समस्त भारतवासिनां सम्माननम् अस्ति इति। इथियोपिया देशस्य प्रधानमन्त्रिणा अदिस् अबाबा इत्याख्ये विमानपत्तने प्रधानमन्त्रिणः नरेन्द्र मोदिनः स्वागतं विहितम्। असौ तत्रत्यं प्रधानमन्त्रिणं मिलित्वा इथियोपिया देशस्य कॉफी इत्येतेन सम्बद्धां पानविषयिणीं सूचनामपि संविभाजितवान्। ज्ञातव्यमस्ति यत् नोबेल इत्येतेन नाम्ना प्रसिद्धस्य शान्तिपुरस्कारस्य विजेता इथियोपिया देशस्य प्रधानमन्त्री अबी अहमद अली इत्यसौ प्रधानमन्त्रिणं नरेन्द्र मोदिनं प्रति विशेष सम्मानं प्रदर्शयन् ततः विमानस्थानकात् वसतिगृहं यावत् प्रधानमन्त्रिणं मोदिनं कारयानं स्वयं सञ्चाल्य प्रापितवान्। राष्ट्रपति पदासीना द्रौपदी मुर्मुवर्या ह्यः विजय दिवसावसरे राष्ट्रपति भवने परमवीर चित्रावल्याः उद्घाटनं कृतवती। एतस्यां परमवीर चक्र सम्मानितानां समेषां 21 विजेतॄणां परमवीराणां चित्राणि प्रदर्शितानि सन्ति। एतस्याः उद्देश्यम् आगन्तुकेभ्यः तेषां राष्ट्रियनायकानां विषये समुचितरीत्या ज्ञापनमस्ति, यैः अस्माकं राष्ट्रस्य रक्षायै अदम्यसङ्कल्पस्य विशिष्टसाहसस्य च प्रदर्शनं कृतम्। एषा तेषां वीरयोधानां स्मृत्यां सम्माननस्य प्रारम्भः अस्ति, यैः मातृभूमिसेवायां स्वप्राणान् आहूतवन्तः। अवधेयमस्ति यत् यासु वीथिषु परमवीराणां चित्रावल्यः प्रदर्शिताः तासु आङ्ग्लेयसहायकाधिकारिणां चित्राणि पूर्वमासन्। भारतीयराष्ट्रियनायकानां चित्राणां प्रदर्शनस्य आरम्भः एषः औपनिवेशिकमानसिकतायाः त्यागस्य, भारतस्य च समृद्धसंस्कृतेः निधीनां शाश्वतपरम्परायाः च सगर्वं समुपस्थापनलक्ष्यान्वितः अस्ति। अत्र पुनरपि विशिष्य ध्येयं यत् परमवीरचक्रं भारतस्य सर्वोच्चं सैन्यसम्माननम् अस्ति, यद् युद्धकाले असाधारणवीरतायै, साहसप्रदर्शनाय, आत्मबलिदानाय च प्रदीयते।
लोकसभायां मनरेगा इत्याख्ययोजनायाः स्थानं नीयमानस्य विकसित भारत जी रामजी इत्येतस्य विधेयकस्य विपक्षेण विधीयमानं विरोधप्रदर्शनम् अभिलक्ष्य केन्द्रीय संसदीय कार्यमन्त्री किरेन रिजिजू इत्यसौ सवाक्प्रहारमुक्तवान् यत् सर्वैः समयस्य मूल्यम् अवगन्तव्यम्। केन्द्रीय मन्त्री तत्र उक्तवान् यत् यदपि देशहिते स्यात् तस्य एव विधेयकस्य अभ्युपगमः भवेत् इति। मनरेगा इत्याख्यायाः योजनायाः नाम्नी जी रामजी योजना इत्येवं परिवर्तिते जाते कांग्रेसदलेन विरोधः प्रदर्शितः अस्ति। एतत् विरोधप्रदर्शनं भाजपा इति दलस्य सांसदः अनुराग ठाकुरः अकारण विरोधमात्रम् इत्येवं प्रतिपादयन् प्रश्नं विहितवान् यदपि कांग्रेसदलम् एतस्याः योजनायाः विरोधं रामजी इत्येतस्य नाम्नः कारणात् करोति उत निर्धनेभ्यः प्राप्यमाणलाभकारणाद् वा। ये एक योजना है गरीब की भलाई के लिए, उसका मानदेय बढ़ाने के लिए, उसको 100 की बजाय 125 दिन की दिहाड़ी दिलाने के लिए, उसको प्रतिवर्ष और आय देने के लिए। अगर प्रियंका जी, राहुल जी और पूरी कांग्रेस पार्टी और विपक्ष इसका विरोध करती है तो क्या वो केवल राम जी के नाम का विरोध करती हैं या गरीब का विरोध करती हैं, जरूरतमंद का विरोध करती हैं? रक्षा संपत् दिवसावसरे दिल्ली छावनी स्थिते रक्षा संपत् भवने विशेष कार्यक्रमस्य आयोजनं ह्यः जातम्। रक्षामन्त्री एतस्य कार्यक्रमस्य मुख्यातिथिः आसीत्। एतदवसरे असौ एतद्वर्षीयान् रक्षामन्त्र्युत्कृष्टता पुरस्कारान् प्रदत्तवान्। स्वसम्बोधने रक्षामन्त्री उक्तवान् यत् सङ्घटनमेतत् बहुप्राचीनमस्ति, किन्तु सत्यपि एवम् अत्र नवीनप्रविधयः सर्वथा स्वीकृताः स्वीक्रियमाणाः अपि इति। असौ एतदपि स्पष्टीकृतवान् यत् देशस्य शक्तेः मापनं कदापि केवलम् अस्त्रैः न भवितुमर्हम्। वस्तुतः समग्र शक्तप्रशासनेन तस्य शक्तेः मूल्याङ्कनं जायते इति। किसी भी राष्ट्र की ताकत केवल हथियारों से नहीं मापी जाती। उसकी असली ताकत उसके सिस्टम, उसके एडमिनिस्ट्रेशन और उसके वैल्यूज में होती है। एडमिनिस्ट्रेशन अगर ईमानदार, ट्रांसपेरेंट और सेंसिटिव हो तो उस राष्ट्र की सबसे मजबूत ढाल बन जाता है। रक्षा संपदा संगठन इसी एडमिनिस्ट्रेटिव इथोस का मैं मानता हूं अपने में एक उदाहरण है। नए भारत की हम बात करते हैं और 2047 तक विकसित राष्ट्र की बात करते हैं तो उसमें ट्रांसपेरेंसी, एफिशिएंसी और अकाउंटेबिलिटी जैसे शब्द अपने आप जुड़ जाते हैं। राज्यसभायां निर्वाचन परिष्कार विषयके ह्यस्तने चर्चाक्रमे सदनस्य नेता अथ केन्द्रीय मन्त्री जेपी नड्डा इत्यसौ निर्वाचनायोगस्य भूमिकायाः प्रशंसाम् अकरोत्। असौ अवदत् यत् निर्वाचनायोगेन देशे वर्षदशकैः स्वतन्त्रं, निष्पक्षं, सफलं च निर्वाचनं सम्पादितमस्ति, यदर्थं तद्नूनम् अभिनन्दनार्हम्। जेपी नड्डा इत्येतेन कांग्रेसदलं साक्षेपं पृष्टं यत् यदा अनेकवर्षदशकावधिं यावत् एकः एव परिवारः शासनतन्त्रे आसीत् तदा निर्वाचनायोगस्य निष्पक्षतायाः विषये कदापि प्रश्नः कथं न जातः इति। केन्द्रीय कृषि मंत्री शिवराज सिंह चौहान लोकसभायां विकसित भारत समाश्वस्ति वृत्त्या आजीविका अभियान विधेयकं प्रस्तुतवान्। विपक्षिदलीयैः विहितैः उत्पादिते भृशं कोलाहलक्रमे केन्द्र प्रशासनेन एतत् परिवर्तनं कृषकाणां, श्रमिकाणां च हितसन्धारकं वर्णितम्। विधेयकमेतत् ग्रामीणपरिवारेभ्यः सपादैकशतदिवसानां श्रमरूपवृत्तेः शक्तीकरणस्य, विकासस्य आश्वस्तिसन्दर्भे केन्द्रितमस्ति। ज्ञातव्यमस्ति यत् विधेयके एतस्मिन् ग्रामीणसार्वजनिककार्येभ्यः एकीकृतायाः विकसित भारत राष्ट्रिय ग्रामीण मूलसंरचनानां संहतेः परिकल्पना कृता अस्ति। माननीय अध्यक्ष महोदय, मैं प्रस्ताव करता हूं कि मुझे विकसित भारत गारंटी फॉर रोजगार एंड आजीविका मिशन ग्रामीण VB जी राम जी विकसित भारत जी राम जी बिल 2025 को सभा में पूरा स्थापित करने की अनुमति दी जाए। केन्द्रीय कृषि मंत्री शिवराज सिंह चौहान अवदत् यत् महात्मा गांधी अस्माकं हृदये निवसति। वयं तस्य विचारान् एव अग्रे सारयन्तः पंडित दीनदयालोपाध्यायस्य कल्पनां च सतीकुर्वन्तः निर्धनानां कल्याणार्थं सततं प्रवृत्ताः स्मः। असौ एतदपि अवदत् यत् वयं शतदिवसानां स्थाने सपादैकशतदिवसानाम् आजीविकायाः आश्वस्तिं प्रयच्छामः इति।
गोवा गताग्निकाण्डप्रकरणे आरोपितयोः लूथरा भ्रात्रोः अद्य दिल्लीतः गोवा राज्यं प्रति नयनम् आरक्षिबलं कुर्यात्। ध्यानास्पदमस्ति यत् तत्र 25 जनानां मृत्योः अभियोगिनौ तौ न्यायालये उपस्थितौ स्याताम्। भारतीय नौसेना अद्य स्वकीयं द्वितीयं MH604 इत्यभिधेयम् उदग्रविमानदलं विशिष्टं प्राप्नुयात्। गोवा राज्ये INS हंसा इत्यत्र INAS 335 ऑस्प्रे इत्याख्यम् उदग्रयानमपि अद्य सेवायां प्रवृत्तं स्यात् इत्यपि अवधेयास्पदं तथ्यम्। दिल्ली विश्वविद्यालयस्य संस्कृतविभागे द्विदिवसीयायाः अन्ताराष्ट्रियशोधसङ्गोष्ठ्याः आयोजनम् अद्य प्रभृति भवेत्। भारतीयज्ञानपरम्परा महाकविकालिदासः च इत्येतस्मिन् विषये सङ्कल्पितायाम् एतस्यां सङ्गोष्ठ्यां देशस्य अनेके विद्वांसाः शोधच्छात्राः च उपस्थिताः भवेयुः। एतस्मिन् विषये एव तावत् दिल्ली विश्वविद्यालयस्य संस्कृतविभागीयः आचार्यः अध्यक्षः च प्रोफेसर् भारतेन्दुपाण्डेयः विवरणं प्रकाशितवान्। दिल्ली विश्वविद्यालयस्थ संस्कृत विभागेन भारतीय दार्शनिकानुसंधान परिषदा च संयुक्ततया एकम् अन्ताराष्ट्रियम् अधिवेशनम् अत्र संस्कृत विभागे आयोज्यते। द्विदिवसीयम् एतद् अधिवेशनम् तत्र भारतीय ज्ञानपरम्परा महाकविकालिदासश्चेति विषयम् आश्रित्य अत्र प्रवर्तमानं भविष्यति। भारतीय ज्ञानपरम्परायाः विविधाः पक्षाः कालिदास कविता सापेक्षतया विमृश्यमाणा भविष्यन्ति। मन्ये कवितामालक्ष्य भारतीय ज्ञानपरम्परायाः एषः कश्चन विमर्शविशेषः सेत्स्यति इति। IPL किंवा इंडियन प्रीमियर लीग इत्येतस्मै ऐषमः समायोजनाय ह्यः क्रीडकान् आलक्ष्य सघोषं क्रयणविक्रयणक्रमे प्रभूतधनराशिः तत्तद्दलीयैः स्वामिभिः व्ययीकृतः। वस्तुतः अबुधाबीनगरे जाते एतस्मिन् समायोजने क्रीडकगतक्रयणविक्रयणक्रमे कोलकाता नाइट राइडर्स इत्येतेन दलेन 20,25 कोटि रूप्यकाणि व्ययीकृत्य ऑस्ट्रेलिया दलस्य क्रिकेट क्रीडायाः सर्वक्षेत्रपटुः क्रीडकः कैमरन ग्रीन इत्यसौ क्रीतङ्गतः। एतेन सह कैमरन ग्रीन इत्यसौ IPL इत्यस्य क्रीडा समायोजनविशेषस्य इतिहासे सर्वतः अधिकधनराशिना क्रीतः महत्तमः वैदेशिकः क्रीडकः संवृत्तः। इतः पूर्वं मिचेल स्टार्क इत्येतम् अतिक्राम्य सर्वतः अधिकरूप्यकैः क्रीतः महनीयः क्रीडकः अभवत्। एतेन सहैव वार्तासंस्करणम् एतत् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।